नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। ॐ नमो भगवते वासुदेवाय। श्रीभगवानुवाच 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 कुतस्त्वाकश्मलमिदम् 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 विषमे समुपस्थितम् विषमे समुपस्थितम् विषमे समुपस्थितम् अनार्यजुष्टमस्वर्ग्यम् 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 अकीर्तिकरमर्जुन अकीर्तिकरमर्जुन अकीर्तिकरमर्जुन। अर्जुन उवाच अर्जुन उवाच अर्जुन उवाच कथं भीष्ममहं संख्ये कथं भीष्ममहं संख्ये कथं भीष्ममहं संख्ये द्रोणं च मधुसूदन द्रोणं च मधुसूदन द्रोणं च मधुसूदन। इषुभिः प्रतियोत्स्यामि इषुभिः प्रतियोत्स्यामि इषुभिः प्रतियोत्स्यामि पूजार्हा वरिसूदन पूजार्ह वरिसूदन पूजार्ह वरिसूदन। कार्पण्यदोषोपहतः स्वभावः कार्पण्यदोषोपहतः स्वभावः कार्पण्यदोषोपहतः स्वभावः। पृच्छामि त्वां धर्मसम्मूढचेताः पृच्छामि त्वां धर्मसम्मूढचेताः पृच्छामि त्वां धर्मसम्मूढचेताः। यच्छ्रेयस्यान्निश्चितं ब्रूहि तन्मे यश्रेयस्यानिश्चितं ब्रूहि तन्मे यश्रेयस्यानिश्चितं ब्रूहि तन्मे। शिष्यस्तेऽहं शादिमां त्वां प्रपन्नम् शिष्यस्तेऽहं शादिमां त्वां प्रपन्नम् शिष्यस्तेऽहं शादिमां त्वां प्रपन्नम्। श्रीभगवानुवाच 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 अशोच्यानन्वशोचस्त्वम् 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 प्रज्ञावादांश्च भाषसे प्रज्ञावादांश भाषसे प्रज्ञावादांश भाषसे। गतासु न गतासूंश्च गतासु न गतासूंश्च गतासु न गतासूंश्च नानुशोचन्ति पंडिताः नानुशोचन्ति पंडिताः नानुशोचन्ति पंडिताः। न त्वेवाहं जातु नासम् न त्वेवाहं जातु नासम् न त्वेवाहं जातु नासम्। न त्वं नेमे जनाधिपाः न त्वं नेमे जनाधिपाः न त्वं नेमे जनाधिपाः। न चैव न भविष्यामः न चैव न भविष्यामः न चैव न भविष्यामः। सर्वे वयमतः परम् सर्वे वयमतः परम् सर्वे वयमतः परम्। देहिनोऽस्मिन् यथा देहे देहिनोऽस्मिन् यथा देहे देहिनोऽस्मिन् यथा देहे। कौमारं यौवनं जरा कौमारं यौवनं जरा कौमारं यौवनं जरा। तथा देहान्तरप्राप्तेर् तथा देहान्तरप्राप्तिर् तथा देहान्तरप्राप्तिर्। धीरस्तत्र न मुह्यति धीरस्तत्र न मुह्यति धीरस्तत्र न मुह्यति। मात्रा स्पर्शास्तु कौन्तेय मात्रा स्पर्शास्तु कौन्तेय मात्रा स्पर्शास्तु कौन्तेय। शीतोष्ण सुख दुःखदाः शीतोष्ण सुख दुःखदाः शीतोष्ण सुख दुःखदाः। आगमापायिनो नित्यास् आगमापायिनो नित्यास् आगमापायिनो नित्यास्। तां स्थितिक्षस्व भारत तां स्थितिक्षस्व भारत तां स्थितिक्षस्व भारत। यं हि न व्यथयन्त्येते यं हि न व्यथयन्त्येते यं हि न व्यथयन्त्येते। पुरुषं पुरुषर्षभ पुरुषं पुरुषर्षभ पुरुषं पुरुषर्षभ। समदुःखसुखं धीरम् समदुःखसुखं धीरं समदुःखसुखं धीरं। सोमृतत्वाय कल्पते सोमृतत्वाय कल्पते सोमृतत्वाय कल्पते। नासतो विद्यते भावो नासतो विद्यते भावो नासतो विद्यते भावो। नाभावो विद्यते सतः नाभावो विद्यते सतः नाभावो विद्यते सतः। उभयोरपि दृष्टोऽन्तस् उभयोरपि दृष्टोऽन्तस् उभयोरपि दृष्टोऽन्तस्। त्वनयोस्तत्त्वदर्शिभिः त्वनयोस्तत्त्वदर्शिभिः त्वनयोस्तत्त्वदर्शिभिः। अविनाशि तु तद्विद्धि अविनाशी तु तद्विद्धि अविनाशी तु तद्विद्धि। येन सर्वमिदं ततम् येन सर्वमिदं ततम् येन सर्वमिदं ततम्। विनाशमव्ययस्यास्य विनाशमव्ययस्यास्य विनाशमव्ययस्यास्य। न कश्चित् कर्तुमर्हति न कश्चित् कर्तुमर्हति न कश्चित्
कर्तुमर्हति अन्तवन्त इमे देहा अन्तवन्त इमे देहा अन्तवन्त इमे देहा नित्यस्योक्ताः शरीरिणः नित्यस्योक्ताः शरीरिणः नित्यस्योक्ताः शरीरिणः अनाशिनो प्रमेयस्य अनाशिनो प्रमेयस्य अनाशिनो प्रमेयस्य तस्माद्युध्यस्व भारत तस्माद्युध्यस्व भारत तस्माद्युध्यस्व भारत ययेनं वेत्ति हन्तारम् येनं वेत्ति हन्तारम् येनं वेत्ति हन्तारम् यश्चैनं मन्यते हतम् यश्चैनं मन्यते हतम् यश्चैनं मन्यते हतम् उभौ तौ न विजानीतो उभौ तौ न विजानीतो उभौ तौ न विजानीतो नायं हन्ति न हन्यते नायं हन्ति न हन्यते नायं हन्ति न हन्यते न जायते म्रियते वा कदाचिन् न जायते म्रियते वा कदाचिन् न जायते म्रियते वा कदाचिन् नायं भूत्वा भविता वा न भूयः नायं भूत्वा भविता वा न भूयः नायं भूत्वा भविता वा न भूयः अजो नित्यः शाश्वतोऽयं पुराणो अजो नित्यः शाश्वतोऽयं पुराणो अजो नित्यः शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे न हन्यते हन्यमाने शरीरे न हन्यते हन्यमाने शरीरे वासांसि जीर्णानि यथा विहाय वासांसि जीर्णानि यथा विहाय वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि नवानि गृह्णाति नरोपराणि नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णानि तथा शरीराणि विहाय जीर्णानि तथा शरीराणि विहाय जीर्णानि अन्यानि संयाति नवानि देहि अन्यानि संयाति नवानि देहि अन्यानि संयाति नवानि देहि नैनं छिन्दन्ति शस्त्राणि नैनं छिन्दन्ति शस्त्राणि नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकः नैनं दहति पावकः नैनं दहति पावकः न चैनं क्लेदयन्त्यापो न चैनं क्लेदयन्त्यापो न चैनं क्लेदयन्त्यापो न शोषयति मारुतः न शोषयति मारुतः न शोषयति मारुतः जातस्य हि ध्रुवो मृत्युर्जातस्य जातस्य हि ध्रुवो मृत्युर्जातस्य हि ध्रुवो मृत्युर् ध्रुवं जन्म मृतस्य च ध्रुवं जन्म मृतस्य च ध्रुवं जन्म मृतस्य च तस्मादपरिहार्येऽर्थे तस्मादपरिहार्यार्थे तस्मादपरिहार्यार्थे न त्वं शोचितुमर्हसि न त्वं शोचितुमर्हसि न त्वं शोचितुमर्हसि देहि नित्यमवध्योऽयम् देहि नित्यमवध्योऽयम् देहि नित्यमवध्योऽयम् देहे सर्वस्य भारत देहे सर्वस्य भारत देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि तस्मात् सर्वाणि भूतानि तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि न त्वं शोचितुमर्हसि न त्वं शोचितुमर्हसि सुखदुःखे समे कृत्वा सुखदुःखे समे कृत्वा सुखदुःखे समे कृत्वा लाभालाभौ जयाजयौ लाभालाभौ जयाजयो लाभालाभौ जयाजयो ततो युद्धाय युज्यस्व ततो युद्धाय युज्यस्व ततो युद्धाय युज्यस्व नैवं पापमवाप्स्यसि नैवं पापमवाप्स्यसि नैवं पापमवाप्स्यसि नेहाभिक्रमनाशोऽस्ति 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 प्रत्यवायो न विद्यते प्रत्यवायो न विद्यते प्रत्यवायो न विद्यते स्वल्पमप्यस्य धर्मस्य स्वल्पमप्यस्य धर्मस्य स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयात् त्रायते महतो भयात् त्रायते महतो भयात् व्यवसायात्मिका बुद्धिर् व्यवसायात्मिका बुद्धिर् व्यवसायात्मिका बुद्धिर् एकेह कुरु नन्दन एकेह कुरु नन्दन एकेह कुरु नन्दन बहुशाखा ह्यनन्ताश्च बहुशाखा हि अनन्ताश्च बहुशाखा हि अनन्ताश्च बुद्धयो अव्यवसायिनाम् बुद्धयो व्यवसायिनाम् बुद्धयो व्यवसायिनाम् यामिमां पुष्पितां वाचम् यामिमां पुष्पितां वाचम् यामिमां पुष्पितां वाचम् प्रवदन्त्यविपश्चितः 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 वेदवादरता पार्थ वेदवादरता पार्थ वेदवादरता पार्थ नान्यदस्तीति वादिनः नान्यदस्तीति वादिनः नान्यदस्तीति वादिनः कामात्मानः स्वर्गपरा कामात्मानः स्वर्गपरा
कामात्मानः स्वर्गपरा जन्म कर्म फलप्रदाम् जन्म कर्म फलप्रदाम् जन्म कर्म फलप्रदाम् क्रिया विशेष बहुलाम् क्रियाविशेष बहुलाम् क्रियाविशेष बहुलाम् भोगैश्वर्य गतिम् प्रति भोगैश्वर्य गतिम् प्रति भोगैश्वर्य गतिम् प्रति भोगैश्वर्य प्रसक्तानाम् भोगैश्वर्य प्रसक्तानाम् भोगैश्वर्य प्रसक्तानाम् तयापहृत चेतसाम् तयापहृत चेतसाम् तयापहृत चेतसाम् व्यवसायात्मिका बुद्धिः व्यवसायात्मिका बुद्धिः व्यवसायात्मिका बुद्धिः समाधौ न विधीयते समाधौ न विधीयते समाधौ न विधीयते त्रैगुण्य विषया वेदा त्रैगुण्य विषया वेदा त्रैगुण्य विषया वेदा निस्त्रैगुण्यो भवार्जुन निस्त्रैगुण्यो भवार्जुन निस्त्रैगुण्यो भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्थो निर्द्वन्द्वो नित्यसत्त्वस्थो निर्द्वन्द्वो नित्यसत्त्वस्थो निर्योगक्षेम आत्मवान् निर्योगक्षेम आत्मवान् निर्योगक्षेम आत्मवान् हरे कृष्ण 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 हरे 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 राम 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 हरे हरे